वैकुण्ठवर्धितबलोत भवत्प्रसादात् अम्बोजयोनिरसहृत्किल जीवदेहान् सास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देववेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यैः तावत्ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवतेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत् यादौरुरोध किल तेन स रुद्रनामा एकादशावयतया च विभिन्नरूपम् रौद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरं तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्ग सम्पूर्यमाण भुवनत्रय भीतचेताः मा प्रजासृजतपश्चर मङ्गलाये त्याचष्टतं कमलभूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्वः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्माधिकानभिसृजन्नत कर्दमं च वाणीं विदाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिः उप्राप्य वंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमत देहमजो विभज्य श्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयस्त्वं गोविन्द मारुतपुराधिपनिरुन्दिरोगान् वैकुण्ठवर्धितबलो